अस्माकं रसप्रकरणम्। विभावेनानुभावेन व्यक्तसंचारिणा तथा रसतामेतिरत्यादि स्थायी भाव सचेतसाम्। विभावः अनुभावः व्यभिचारी भावः अथवा संचारी भावः एतैः अभिव्यक्तः सचेतसां स्थायी भावः सहृदयानाम् अन्तः किं जातं भवतः? ओ सैनिकवत् दृष्टः तस्मात् सत्यं बहु डेञ्जर् भवति। सहृदयानाम् अंतःकरणे स्थितः स्थायी भावः रतिः हासः शोकः इत्यादयः स्थायी भावाः पूर्वसत्रे भवद्भिः दृष्टाः। स्थायी भावः रसताम् एति रसत्वं प्राप्नोति। स्थायी भावः रसः विभावेन अनुभावेन व्यभिचारी भावेन च अभिव्यक्तः सहृदयानाम् अंतःकरणे स्थितः रत्यादि स्थायी भावः रसः। लोके विद्यमानाः ये पदार्थाः सन्ति, पदार्थाः यदा कविशब्देन उपस्थाप्यन्ते तदा तेषां विभावः इति नाम भवति। तदा पदार्थः इति न वक्तव्यम्। कविशब्देन उपस्थाप्यमानाः लौकिकपदार्थाः विभावाः इति उच्यन्ते। तत्र कारणं भवताम् अग्रे ज्ञास्यते। विभावः अनुभावः व्यभिचारी भाव अथवा संचारी भाव। तत्र प्रथमः अंशः विभावः। विभावः कविशब्देन वर्ण्यमानः लौकिकपदार्थः, कविशब्देन उपस्थाप्यमानः लौकिकपदार्थः। यः कोऽपि मूर्तामूर्तपदार्थाः ये केऽपि स्युः लोके पदार्थः इत्युच्यते। लोके यदा तदेव कवेः वाक्ये भवति। यथा लोके हिमालयः भवति। वयं प्रवासं कृत्वा तत्परिसरं गत्वा हिमालयपर्वतं यदा पश्यामः तदा हिमालयः पदार्थः। स एव पर्वतः अस्त्युत्तरस्यां दिशि देवतात्मा इत्यादि बहुभिः पद्यैः कालिदासस्य काव्ये यदा अस्माभिः दृश्यते, ज्ञायते, अनुभूयते तदा तस्य विभावः इति नाम। विशेषेण भाव्यते निष्पाद्यते इति विभावः। पश्यन्तु, रामस्य पत्नीवियोगप्रसङ्गः विद्यते वाल्मीकिरामायणे। लोके कश्चित् जनः पत्न्या वियुक्तः सन् कुत्रचित् दुःखं कुर्वाणः अस्ति चेत् अस्माकमपि दुःखं भवति। पत्न्या वियुक्तः कश्चन जनः शोचन् तिष्ठति। तं जनं दृष्ट्वा अन्येपि खिन्नाः भवन्ति। पुनः तस्य जनस्य तादृशी दशा भवतु इति कोऽपि न इच्छति।
किन्तु ईदृश एव प्रसङ्गः यदा कविशब्देन वर्ण्यते, यथा वाल्मीकिरामायणे रामस्य पत्नीवियोगशोकः वर्णितः, तदा तत् रामस्य पत्नी वियोगजन्यशोकं वयं काव्यमाध्यमेन आस्वादयितुम् इच्छामः। तर्हि सामान्यदृष्ट्या द्वयोः वृत्तान्तस्य साम्यम् अस्ति चेदपि कविशब्देन वर्ण्यमानस्य पत्नी वियोगरूपवृत्तान्तस्य वर्णनं किञ्चित् भिन्नम् अनुभवं जनयति। यतोहि तत्र वयम् आस्वादं कुर्मः। आस्वादः नास्ति इति वक्तुं न शक्यं। वाल्मीकिरामायणग्रन्थ एव नष्टः स्यात्। वाल्मीकिरामायणग्रन्थे यदि शोकः अनुभूयते इति स्वीक्रियते तर्हि ग्रन्थः इदानीं न जीवति स्म। सर्पाद् भीतिः, व्याघ्राद् भीतिः, मृत्योः भीतिः इत्यादिरूपेण वाल्मीकिरामायणादपि शोकः इति लोके वार्ता वर्तते स्म। तथा तु नास्ति। तर्हि वाल्मीकिरामायणाद् उपस्थाप्यमानः शोकः लोकसामान्यप्रसङ्गात् उपस्थाप्यमानः यः शोकः अस्ति ततः भिन्नः शोकः। अतएव वाल्मीकिरामायणे वर्णिताः लौकिका ये वृत्तान्ताः अपि सहृदयानाम् अन्तःकरणेषु भिन्नमेव अनुभवं जनयन्ति इति कारणात् ते विभावाः न पदार्थाः। विशेषेण किञ्चित् भिन्नरूपेण पृथग्रूपेणैव पदार्थः तत्र भाव्यते, निष्पाद्यते अनेन इति विभावः। कविशब्देन उपस्थाप्यमानः लौकिकपदार्थः यस्य स्वारस्यम् एवमस्ति। अनुभावः विभावनिष्ठाः चेष्टाः अनुभावाः इति उच्यते। विभावशब्दस्य एवं स्वीकारः शक्यते वर्णनीयः पदार्थः। कविना वर्ण्यः पदार्थः विभावः। कविः मेघं वर्णयितुमुद्युक्तश्चेत् तत्र विभावः मेघः। मेघस्य काश्चन क्रियाः सम्भवन्ति, विभावाः सम्भवन्ति, चेष्टाः सम्भवन्ति। चेष्टाः एक्शन्, क्रियाः, व्यापाराः सम्भवन्ति। व्यापाराः अनुभावाः इति उच्यन्ते। वृक्षस्य वर्णनं करोति, तत्रापि काश्चन एवं स्पन्दनादिक्रियाः भवन्ति। विभावे वर्णनीयपदार्थे विद्यमानाः चेष्टाः, क्रियारूपाः, व्यापाराः अनुभावाः इति उच्यन्ते। कस्यचित् बालकस्य वर्णनं भवति चेत् तत्र बालकस्य भाषणं, तस्य चलनं, धावनं, क्रीडनं इत्याद्याः याः क्रियाः उपलभ्यन्ते तासाम् अनुभावः इति नाम। तस्य वीक्षणं यत्किञ्चित् एक्शन् भवतु तद् एक्शन् अनुभावः इति शब्देन उच्यते। भावशब्दस्य पदार्थः इत्यर्थः। विभावः विशिष्टः कश्चन अयं भावः। लोके यथा अस्ति तथा नास्ति इत्यर्थः। काव्ये वर्ण्यमानः पदार्थः विशिष्टः एव भावः। तं भावम् अनुसृत्य भवति इति कारणात् अनुभावः। प्रधानं पदार्थं कञ्चन आश्रित्य खलु क्रिया भवति, तस्मात् अनुभावः। रामः वर्णनीयश्चेत् रामस्य क्रियाः राममाश्रित्य एव वर्तन्ते, तस्मात् क्रियाः अनुभावाः। सञ्चारिभावाः अथवा व्यभिचारिभावाः नाम अस्थिराः केचन मानसिकाः भावाः। लज्जा, ग्लानिः, हठः, छलम्
इत्याद्याः भावाः मनसि विद्यमानाः, मात्सर्यं, नाना सन्ति खलु भावाः। 33 व्यभिचारि भावाः सन्ति इति नाट्यशास्त्रे वर्णितमस्ति। लज्जादयः व्यभिचारि भावाः, किञ्चित् कालपर्यन्तं तिष्ठति पुनः अपगच्छति, अत एव सञ्चारी व्यभिचारी। व्यभिचारः नाम अस्थिरता। तत् न्यायशास्त्रे भवताम् इदानीं तर्कसङ्ग्रहग्रन्थः अस्ति खलु। व्यभिचारः भवति लक्षणस्य इति उच्यते। व्यभिचारशब्दस्य कः अर्थः? लक्षैकदेशे न तिष्ठति, अन्यत्रापि तिष्ठति। अस्थिरता इत्येव अर्थः। अनैकान्तिकदोषः इत्यपि व्यवहारः अस्ति। अनैकान्तिकदोषः नाम व्यभिचारदोषः। लक्षैकदेशे न तिष्ठति, अनैकान्तो भवति, अनैकान्तदोषः। एकान्तः नाम एकत्र एव अन्तं प्राप्नुयात्। अनैकान्तः नाम नाना अन्ताः यस्य। अनैकान्तः एवमपि भवति, एवमपि भवति, एवमपि भवति, अनैकान्तदोषः। तथा चौराः कथयन्ति, पोलिस् जनाः यदा तान् गृहीत्वा पृच्छन्ति तदा कदा त्वया एतत् स्वीकृतम् इति कथयति। मया ह्यः कृतं, पूर्वं कार्यं न कृतवान् वा? पूर्वं कदापि न कृतं, चौर्यं न कृतम् इति वदति। ततः परम् अन्यः परिशील्यते, अन्यः कथयति अस्माभिः वर्षद्वयादारभ्य इत्थं क्रियमाणमस्ति इति कथयति। इदानीं चौर्यं केवलं ह्यः कृतमिति उक्तवान् अयं, वर्षद्वयादिति सः उक्तवान्, तर्हि अस्य चौर्यं केवलं ह्यः न वर्षद्वयादपि आसीदिति ज्ञायते। तर्हि एकान्तः न जातः अस्य वाक्यस्य। प्रथमः चौरः यत् स्टेट्मेण्ट् प्रदत्तवान् तद् वाक्यं मिथ्या इति स्पष्टतया ज्ञायते। एकान्तः नास्ति, अनैकान्तः दृश्यते, नाना अन्ताः दृश्यन्ते। व्यभिचारदोषः अस्ति। न्यायशास्त्रेपि तथा। लक्षैकदेशे यदि लक्षणसङ्गमनं न भवति तर्हि अनैकान्तदोषः। एकान्तः आवश्यकः अस्ति, एकत्रैव लक्षणसमन्वयः स्यात्। तथा न भवति चेत् अनैकान्तदोषः। अनैकान्तदोष एव व्यभिचारदोषः इत्युच्यते। व्यभिचरितुं शीलम् अस्य अस्ति इति व्यभिचारी भावः। शृङ्गारभावः सम्यक् उत्पद्यमानः अस्ति चेत् मध्ये किञ्चित् लज्जा, किञ्चित् भयं। लज्जा किञ्चित् आगच्छति, अपगच्छति, भयं किञ्चित् उत्पद्यते, अपगच्छति। शृङ्गारभावस्तु दृढीयान् तिष्ठति एव, सः स्थायी। अयम् आगच्छति गच्छति, गमनागमनं करोति, व्यभिचारी। भगवद्गीतायां भवद्भिः ज्ञायते, अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मनिग्रहः इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्ममृत्युजराव्याधिदुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टो प्रतिष्ठो मयि चानन्ययोगेन भक्तिरव्यभिचारिणी। अव्यभिचारिणी मयि भक्ति, स्थिरा भक्तिः इत्यस्मिन् अर्थे प्रयोगः। व्यभिचारिणी भक्तिः चेत् अनैकान्ता भक्ति, एकनिष्ठा भक्तिर्भवेत्। अनैकान्ता भक्तिः इष्टार्थं न जनयति। जनाः तथा चिन्तयन्ति, लोके तथा अस्ति। यत्किञ्चित् कार्यार्थम् एनं पूजयति, अन्यकार्यार्थं किं कुर्मः? ईश्वरं पूजयामः। ईश्वरं विष्णुः मास्तु, ईश्वरं पूजयामः, पूजयति। अन्यत् किञ्चित् कष्टं भवति तदा ईश्वरस्य पूजया प्रायः न भवेत्, कालीं पूजयामः।
एवं करोति। अनेकान्तभक्तिः इति उच्यते। एवं न भवेत्। एकनिष्ठभक्ति, एकनिष्ठभक्तेः अर्थः उच्यते चेत् लोककाः आश्चर्यरूपेण तत् स्वीकुर्वन्ति। किमेतत् इति पश्यन्ति। यतोहि एकनिष्ठभक्तिः जनैः न कल्प्यते। उदाहरणं, कालीमन्दिरं गच्छति चेत् इदानीं श्रीरामकृष्णः गुरुः इति यैः स्वीकृतः अस्ति, तेषां भावः इत्थं भवेत्। कालीमन्दिरं गच्छति चेदपि भगवान् रामकृष्ण एव अत्र अस्ति। शिवमन्दिरं गच्छति, रामकृष्ण एव अत्र इत्थमस्ति इति स्वीकरणीयम्। भक्तिरव्यभिचारिणी। तत्र रामकृष्ण एव भावनीय, न अस्माभिः शिवः भाव्यते, शिवः रामकृष्ण इति चिन्त्यते इति तत् मानवेन न भवति, केवलं कण्ठशोभा पण्डितानां। प्राक्टिकलि तत् न भवति, प्राक्टिकलि न भवति। शोभार्थं, कण्ठशोभार्थं, वाग्मित्वप्रदर्शनार्थं विष्णुः, राम, कृष्ण, शङ्कर सर्वे समानाः इति वक्तुं शक्यते। प्राक्टिकलि प्रदर्शयति न भवति। अव्यभिचारिणी भक्तिः आवश्यकी इत्युक्तः। व्यभिचारिणी नाम अनेकान्ता भक्तिः, अनेकनिष्ठा भक्तिः। तेन परमार्थसिद्धिः न भवति। तमेव शरणं गच्छ सर्वभावेन भारत। तम एव इति एवकारेण अपरं निवारयति। तमेव। तत्रापि सर्वभावेन इति बहु सीरियस् सेण्टेन्स् अस्ति। सर्वभावेन। अव्यभिचारिणी इत्यस्य तथार्थः केवलं लक्षैकदेशे यः तिष्ठति सः अव्यभिचारी, लक्षैकदेशे न तिष्ठति चेत् व्यभिचारी। एवं सर्वत्र एव। व्यभिचारिणी इति परसंगकर्त्री नारी उच्यते। व्यभिचारिणी अर्थात् नार्याः धर्मः कः? केवलं भर्तृमात्रे निष्ठा स्यात्। स्वभर्ता यः अस्ति पतिः, तन्मात्रनिष्ठा स्यात्। यदा सा पुरुषान्तरनिष्ठा भवति तदा व्यभिचारिणी इति उच्यते। एवं केवलं नारीषु एव न, सर्वत्र पुरुषः अपि भवितुमर्हति। केवलं नारीणामिति अस्माभिः चिन्तनं न कर्तव्यं। पुरुषाः अपि तादृशाः दृश्यन्ते। एवं सर्वे जनाः कर्मकराः, सर्वे तथा कर्तव्यात् कर्तव्यं त्यक्त्वा अन्यत्रैव रमते चेत् व्यभिचारदोषः। व्यभिचारः किमर्थमागतं? सञ्चारी भावः नाम अस्थिरभावः। व्यभिचारी भावः इति भरतमुनिः सूत्रे उक्तवान्। विभाव अनुभाव व्यभिचारि संयोगात् रसनिष्पत्तिः इति भरतमुनेः सूत्रं। व्यभिचारी शब्दः तत्र प्रयुक्तः, तस्य अर्थः अयमेव भवति। एवं कवेः वाक्ये विभाव अनुभाव सञ्चारी भावानां वर्णनं भवति। तेन वर्णनेन सहृदयानाम् अन्तःकरणस्थः रत्यादिः भावः, तत्र यादृशं वर्णनम् अस्ति तादृशभावः अन्तःकरणे अभिव्यक्तो भवति। अन्तःकरणे स्थितस्य तस्य भावस्य नाम भवति स्थायी भावः इति। भावः नाम भावना। स्थायी भावस्य अभिव्यक्तिः भवति, अभिव्यञ्जनं भवति। तथा अभिव्यक्तः स्थायी भावः रसः। अभिव्यक्तस्यैव स्थायी भावस्य रसः इति नाम। यदा सः अभिव्यज्यमानावस्थायां न भवति तदा न रसः। यथा समुद्रे एवं
समुद्रस्य उच्चावचत्वं वायुकारणात् भवति, एवं वेरियेशन् भवति, तदा तरङ्गः इति नाम भवति। वायुकारणात् उच्चावच वच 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 वचचत्वं यदा न भवति तरङ्गः इति वक्तुं न शक्यं समुद्रः। तथैव अभिव्यक्तावस्थायां स्थायी भावः रसः, तद्भिन्नकाले न रसः, स्थायी भावः। समुद्र एव तरङ्गः खलु, एवं समुद्र एव तरङ्गः, किन्तु भिन्नशब्दप्रयोगः अस्माभिः क्रियते। सचेतसां नाम सहृदयानां, सचेताः सचेतसौ सचेतसः इति शब्दः, सचेतसाम् इति षष्ठी, सहृदयः सचेताः। रस सूत्रं मुनिः कृतवान् आसीत्, तस्य सूत्रस्य अनुवादरूपेण प्रथमं कारिकां विरचितवान्। रसः नाम कः इति प्रश्ने सति एषा कारिका अस्माभिः वक्तव्या। विभावेनानुभावेन व्यक्तसञ्चारिणा तथा रसतामेति रत्यादि स्थायी भाव सचेतसाम् इति रसलक्षणकारिका भवति। अस्य विवरणम् एषः करोति। प्रवेशार्थं मया किञ्चित् विवरणं कृतम्, एषः स्वीयं विवरणम् इदानीं ग्रन्थे करिष्यति। विभावादयो वक्ष्यन्ते। विभावः इति यः अर्थः अस्ति सः अर्थः अग्रे वक्ष्यते। सात्विकाश्च अनुभावरूपत्वा न पृथगुक्ता सत्यम्। सात्विकभावाः इति अष्टौ स्थायिभावाः सन्ति। स्वरभङ्गोत वेपथुः वैवर्ण्यम् अश्रुप्रलयः इत्यष्टौ सात्विकाः स्मृताः इत्यस्ति। सात्विकभावाः अष्टौ सन्ति, अष्टौ सात्विकभावाः। कारिकां स्मृत्वा कदाचित् वक्ष्यामि। स्तम्भस्वेदोऽथ रोमाञ्चः स्वरभङ्गोऽथ वेपथुः वैवर्ण्यम् अश्रुप्रलयः इत्यष्टौ सात्विकाः स्मृताः। सात्विकभावः अस्माकं चित्ते सत्त्वगुणस्य आविर्भावः उद्रेकः यदा भवति तदा एवम् अष्टौ भावाः अस्माभिरनुभूयन्ते। समीचीनं गानं शृण्मः चेत् अश्रुपातः भवति, भजनं कुर्मः चेत् अश्रुपातः भवति। अश्रुपातः भवति चेत् तत्र वैवर्ण्यम् अश्रुपातः भवति चेत् तस्य सात्विकभावः इति। सात्विकगुणः यः अस्ति अस्माकम् अन्तःकरणस्य, सात्विकगुणेन उत्पद्यमानः भावः, ते अष्टौ भावाः सन्ति। स्तम्भः एकत्रैव स्थगितो भवति, आश्चर्यचकितो भूत्वा, स्पन्दनमेव न भवति। स्वेदः रोमाञ्चः, स्तम्भस्वेदोऽथ रोमाञ्चः स्वरभङ्गः, गद्गदकण्ठः भवति। स्वरभङ्गः वेपथुः कम्पनं, वैवर्ण्यं मुखभावस्य व्यत्यासः भवति। अश्रु प्रलयः एकत्रैव लीनो भवति, बाह्यस्पन्दनमेव न तिष्ठति। अष्टौ भावाः इत्यस्य नाट्यशास्त्रे अस्ति, अलङ्कारशास्त्रेपि स्वीक्रियते। एते एव भावाः मधुसूदनसरस्वत्या मोक्षोपायत्वेन स्वीकृताः सन्ति भगवद्भक्तिरसायनग्रन्थे। तद्वयं परं पश्यामः। ते अष्टौ सात्विकभावाः सन्ति, चित्तवृत्तिरूपेण सन्तः अपि अत्र न उक्ताः खलु इति चेत्
अनुभावरूपेणैव स्वीक्रियन्ते अस्माभिः। यथा अश्रुः एक्शन् भवति, स्तम्भः एक्शन् भवति, कम्पनम् एक्शन् भवति। एक्शन् चेत् अनुभावरूपेण अस्माभिः स्वीक्रियते। अत्र सात्विकाश्चानुभावरूपत्वात् न पृथगुक्ताः। अनुभावरूपत्वात् पृथक् न अत्र लक्षणकारिकायाम् अस्माभिः न उक्ताः। वस्तुतः विभावः, अनुभावः, सञ्चारिभावः, सात्विकभावः इति वक्तव्यम्। सात्विकभावः अस्माभिः न उच्यते अत्र कारिकायां। किमर्थम्? अनुभावः इति शब्देन गतार्थः भवति। तो चेष्टारूपेणैव सात्विकभावः भवति। चेष्टा अनुभावः इति अस्माभिः व्यवह्रियते, गतार्थः अयम्। व्यक्तः दध्यादिन्यायेन रूपान्तरपरिणतः व्यक्तीकृतो रसः न तु दीपेन घटैव पूर्वसिद्धो व्यज्यते। सत्यम्। तत् उदाहरणं सम्यक् नास्ति। उदाहरणं दर्पणकारस्य सम्यक्, मया उक्तम् उदाहरणमेव बहु सम्यक् अस्ति। मया उक्तमेव सम्यक् अस्ति। किं कथयति अयं? व्यक्तः स्थायीभावः रसः इति कारिकायाम् अन्वयः अस्ति। व्यक्तः स्थायीभावः रसः इति कथ्यते चेत् तत्र व्यक्तिः कथम् इति प्रश्नः भवति। अत्र वयं रात्रौ अन्धकारे यदा स्विच् आन् कुर्मः तदा अत्रत्याः पदार्थाः अभिव्यक्ताः भवन्ति। पूर्वस्थिताः अर्थाः अन्धकारकारणात् न दृश्यन्ते स्म। यदा दण्डदीपः ज्वालितः अस्माभिः तदा दृष्टाः भवन्ति। तर्हि प्रकाशः पदार्थम् अभिव्यञ्जयति इति अत्र भवति। प्रकाशः पदार्थम् अभिव्यञ्जयति, पदार्थं न सृजति, स्थितमेव पदार्थं प्रदर्शयति। तत्रापि अभिव्यक्तिः इति प्रयोगः अस्ति सम्प्रदाये। पुनः क्षीरं यदस्ति, क्षीरं तत्र क्षीरे वस्तुतः दधि सुप्तरूपेण अस्ति। दधि तत् क्षीरमेव दधिरूपेण स्थितं भवति। क्षीरमेव अत्रापि क्षीरं दधिरूपेण अभिव्यक्तम् इति प्रयोगः। तर्हि रसः प्रदीपेन घटः यथा अभिव्यज्यते तथा विभावादिभिः रसः न अभिव्यज्यते। दीपेन घटः यथा अभिव्यज्यते, दण्डदीपेन पदार्थाः यथा अभिव्यज्यन्ते तथा विभावादिभिः रसः न अभिव्यज्यते। प्रदीपः घटम् अभिव्यञ्जयति। कथम् अभिव्यञ्जयति? यदि घटः पूर्वं सिद्धः अस्ति तर्हि अभिव्यञ्जयति। यथा वाचस्पतिमिश्रः उक्तवान् तत्त्ववैशारदी व्याख्याने, यदि घटो नास्ति तर्हि दीपसहस्रेणापि नायं शक्यो अभिव्यङ्क्तुम्। घट एव नास्ति चेत् प्रकोष्ठे सहस्रं दीपान् आनीय वयम् अन्वेषणं कुर्मश्चेदपि घटः न लभ्यते। तथा एव घटः पदार्थस्य अभिव्यञ्जकः। यदि पदार्थः पूर्वं सिद्धः अस्ति, अत्र रसः पूर्वसिद्धपदार्थः न।
अंतःकरणे पूर्वं सिद्धः नास्ति रसः, किन्तु असिद्धः अपि अभिव्यज्यते। कथं? दध्यादिन्यायेन। दधि पूर्वं न दृश्यते क्षीरे, अम्लता अस्माभिः न अनुभूयते, किन्तु परमभिव्यज्यते। तस्मात् पूर्वं दधि अस्ति इति प्रयोगनात् पूर्वं क्षीरम् इति नाम, परं दधि इति नाम, एवं पूर्वं स्थायी भावः इति नाम, परं रसः इति नाम। दध्यादिन्यायेन अभिव्यक्तः स्थायी भावः रसः। घटप्रदीपन्यायेनाभिव्यक्तः इति न वक्तव्यम्, यतोहि पूर्वसिद्धः रसः न भवति। अभिव्यक्तः नाम दध्यादिन्यायेन इति वक्तव्यम्। अभिव्यक्तः दध्यादिन्यायेन, रूपान्तरपरिणतः, व्यक्तीकृतः, अन्यरूपं प्राप्तः। पूर्वं स्थायी भावः, परम् अन्यरूपमेव प्राप्नोति। तथा अंगारः यथा भवति, अंगारः पूर्वं मषी इत्युच्यते, मषी, बहु कृष्णवर्णीयः भवति। यदा वयं रक्त अंगारस्य स्पर्शं तस्य एवं कुर्मः, एकनिमेषानन्तरं किं भवति? अत्रापि अग्निः लग्नो भवति। इदानीं मषी इति न व्यवहारः, अंगारः इति व्यवहारः। तद्वत् रूपान्तरपरिणतः, पूर्वम् असिद्धः, व्यक्तीकृत एव रसः, न तु दीपेन घट इव पूर्वसिद्धो व्यज्यते। दीपेन घटः यथा पूर्वं सिद्धः सन् अभिव्यज्यते, तथा न भवति अत्र। एतत् त्वया उक्तं वा, एतत् त्वया कल्पयित्वा उक्तं वा, अथवा पूर्वे पंडिताः उक्तवन्तो वा इति केचन शङ्कां कुर्युः इति स्वयं कथयति। तदुक्तं लोचनकारैः। लोचन भवतः कल्पना चेत् नाङ्गीक्रियते। अटेस्टेशन् आवश्यकमस्ति, अटेस्टेशन्। लोचनकारैरुक्तं किमुक्तं? रसाः प्रतीयन्ते इति तु ओदनं पचति इति वद्व्यवहारः प्रथमोद्योते उच्यते। काव्यस्यात्मा स एवार्थस्तथा चादिकवेः पुरा क्रौञ्चद्वन्द्वयोगोऽर्थः शोकः श्लोकत्वमागतः इति ध्वन्यालोकस्य कारिकां व्याख्यान् अभिनवगुप्तः लोचनग्रन्थे एवं लिखति वस्तुतः। रसाः प्रतीयन्ते, रसाः प्रतीयन्ते, रसाः ज्ञायन्ते इति उच्यते। अयं कीदृशः व्यवहारः? ओदनं पचति इति वद्व्यवहारः। ओदनं पचति एवं प्रयोगः अस्ति। ओदनं पचति, स्तुतः तण्डुलं पचति इति वक्तव्यम्। तण्डुलस्य पाकः शक्यः, ओदनः पक्व एव, तस्य पाकः न भवति पुनः। अथापि ओदनं पचति। तद्वत् रसः अभिव्यज्यते, रसः प्रतीयते। रसः प्रतीयते नाम वस्तुतः प्रतीतिरेव रसः, प्रतीतिः न प्रतीयते, प्रतीतिः न प्रतीयते। वस्तुतः प्रतीतिः रसः, फीलिंग, संवेदनम्। संवेदनं ज्ञायते इति न। अस्माकं जीवने सर्वे व्यवहाराः द्वैतात्मकाः। घटः अस्ति, घटो ज्ञायते,
तस्मात् घट यत् ज्ञानमस्ति तद् ज्ञानं घटविषयकं भवति। उत्पीठिका अस्ति इति मया उच्यते चेत् मम चित्ते उत्पन्नं ज्ञानम् उत्पीठिका विषयकं भवति। अर्थात् तत्र विषयः ज्ञानं, विषयी घटः इति द्वयं तिष्ठति। किन्तु अद्वैतादिदर्शनेषु प्रतिपाद्यमानं यद् ब्रह्म अस्ति तत्र द्वयं न तिष्ठति। ब्रह्मणि आनन्दः न, ब्रह्मणि न ज्ञानं, ब्रह्म एव आनन्दः, आनन्द एव ब्रह्म, ज्ञानमेव ब्रह्म, ब्रह्मणि ज्ञानम् इति न। एतत् भवतां प्रथमस्तरे किञ्चित् दुर्ग्रहं भवति, किञ्चित् ग्रहणे क्लेशः भवति। कथम् एवं भवति? प्रतीतिः एव रसः वस्तुतः। यदि रसः अस्ति तर्हि प्रतीतिरूपेण, ज्ञानरूपेण तिष्ठति। ज्ञानस्य ज्ञानमिति, ज्ञानं नाम फीलिङ्ग् इति मया वदति, लैव् फीलिङ्ग्। यत् लैव् फीलिङ्ग् भवति, लैव् फीलिङ्ग् ज्ञानमिति नास्ति। लैव् फीलिङ्ग् तदेव ज्ञानम्। किन्तु द्वैतबुद्ध्या अस्माभिः जीवनं कुर्वद्भिः इदं शीघ्रं ग्रहीतुं न शक्यं। किन्तु बहु सम्यक् उक्तवान्। तत्र ज्ञानं ज्ञेयम् इति यदा पृथक् न भवति तदा केवलं प्रतीतिः अवतिष्ठति, त्रिपुटीलयः भवति। तस्मात् रसाः प्रतीयन्ते इति तु ओदनं पचति इति वद्व्यवहारः। ओदनं पचति, पुनरुक्तिः दृश्यते खलु, ओदनं पचति, तद्वत् रसः प्रतीयते। रसः प्रतीयते। यतोहि रसः यस्मिन् क्षणे तिष्ठति तस्मिन् क्षणे प्रतीयमानावस्था एव तस्य। अप्रतीयमानः रसः न तिष्ठति। यथा अप्रतीयमानः तरङ्गः अस्ति वा समुद्रे, अप्रतीयमानावस्थायां नायं रसः समुद्रः। यदि प्रतीयमानावस्था अस्ति तर्हि तरङ्ग एव। रसः यस्मिन् क्षणे अस्ति तदा प्रतीतिः एव। रसः अप्रतीयमानावस्थायामपि अस्ति चेत् अप्रतीयमानस्य सम्प्रति प्रतीतिः इदानीं रसः प्रतीयते इति शक्यं वक्तुम्। तस्मात् लोचनकारेरुक्तं रसाः प्रतीयन्ते इति तु ओदनं पचति इतिवत् व्यवहारः भवति। व्यवहारः अयम्, अर्थात् अवास्तविकः। शब्दज्ञानानुपाती वस्तुशून्यः विकल्पः इति पतञ्जलेः योगसूत्रमस्ति। शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः, वैकल्पिकव्यवहारः भवति। यथा राहोः शिरः, राहोः शिरः, राहोः शिरः सम्यक् भवति वा? राक्षसस्य शिरः कर्तनं कृतवान् विष्णुः, तदा शिरोभागस्य राहुः इति नाम, देहभागस्य कबन्धः इत्युच्यते, कबन्धस्य केतुः इति नाम जातम्। इदानीं राहुः शिरः, शिरः एव राहुः। तथापि तथा लोके व्यवहारः अस्ति। शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः इति योगशास्त्रे भवन्तः पठिष्यन्ति। वैकल्पिकव्यवहारः। लोके तु किञ्चित् स्पष्टीकरणार्थं तथा उच्यते। केचन कथयन्ति हाईवे रोड इति कथयति।
श्रुतमस्ति वा भवद्भिः हाईवे रोड अत्र मम पार्श्वगृहे कश्चन कथयति गाय का गोमूत्र गाय का गोमूत्र चाहिए गावः गोमूत्रम् आवश्यकम् कथमस्ति अयं व्यवहारः गाय का गोमूत्र विकल्प व्यवहारः इत्युच्यते एवं लोके हास्यमपि अस्ति वयं कार्यक्रमं प्रति कदाचित् गच्छामः तदा तत्र परिचितः कोऽपि तिष्ठति ओ सम्प्रति आगतवान् वा इति पृच्छति सम्प्रति आगच्छन्तं मां पश्यन्नस्ति सम्प्रति आगतवान् वा इति पृच्छति भोजनं समाप्यते अस्माभिः भोजनसमाप्त्यनन्तरं हस्तप्रक्षालनार्थं गच्छामः तदा अन्यः पृच्छति कृतं वा भोजनं कृतं वा हस्तप्रक्षालनार्थं गच्छन् अस्मि क्यू मध्ये अस्मि कृतं वा नास्ति वा इत्थं व्यवहारः अस्ति भोजनं कृतं वा हा कृतं हस्तप्रक्षालनार्थमेव क्यू मध्ये स्थितः एवं व्यवहारः अस्ति विकल्पव्यवहारः वस्तुतः प्रतीतिः एव रसः न रसः प्रतीयते ज्ञानज्ञेययोः भेदानुभवः अस्ति चेदेव पदार्थः ज्ञायते इति भवति यत्र भेदः न भवति तदा पदार्थः ज्ञायते इति न व्यवहारः